CIET NCERT द्वारा प्रस्तुतमस्ति सप्तम कक्षायाः संस्कृतध्वनि पाठ्यपुस्तकं दीपकम्। सप्तमः पाठः ईशावास्यम् इदं सर्वम्। पृष्ठसङ्ख्या 170। पृष्ठस्य दक्षिणभागे एकं QR कोड् अस्ति। अत्र QR कोड् मध्ये पाठसम्बद्धां सन्दर्भसामग्रीं प्राप्नुमः। अत्र पृष्ठे बहूनि चित्राणि सन्ति। प्रथमे चित्रे एका शिक्षिका कक्षायां छात्रान् बोधयति। छात्राः ध्यानेन शृण्वन्ति। शिक्षिका वदति, अयि भो बालाः, किं भवन्तः जानन्ति ईश्वरः कुत्र अस्ति? एतत् श्रुत्वा एकस्याः बालिकायाः मनसि ईश्वर इति शब्दं श्रुत्वा मन्दिरस्य चित्रम् आयाति। सा वदति, मन्ये ईश्वरः देवालये भवति। द्वितीये चित्रे शिक्षिका पुनः छात्रान् सम्बोधयति। वत्साः, ईश्वरः न केवलं देवालये अपि तु सर्वत्र व्याप्तः अस्ति। बालकः वदति, तत् कथम् आचार्ये? शिक्षिका वदति, किम् ईशावास्यमिदं सर्वम् इति न श्रुतवन्तः? तृतीये चित्रे शिक्षिका बालकान् वदति, किम् ईशावास्यमिदं सर्वम् इति न श्रुतवन्तः? तर्हि एकः बालकः वदति, नैवार्ये, तस्य कः अर्थः? शिक्षिका बोधयति, एतत् सर्वं जगत् ईशेन व्याप्तमस्ति। ईश्वरः सर्वत्र अस्ति इति अर्थः। अपरस्मिन् चित्रे बालकाः वदन्ति, मन्ये ईश्वरः वृक्षे, कक्षायां, शिलायां, क्रीडाङ्गणे चापि अस्ति किम्? शिक्षिका बोधयति, आम्, ईश्वरः सर्वत्र अस्ति। पुरा कश्चन भवादृशः अल्पवयस्कः बालः ईश्वरः सर्वत्र अस्ति इति दर्शितवान्। इदानीं तमेव प्रसङ्गं पठामः। अनन्तरम् अभिनयसहितं नाटकमपि करिष्यामः। पृष्ठसङ्ख्या 270। हिरण्यकशिपुः सभा। राजभटः, अयि भो सावधानाः तिष्ठन्तु। राजाधिराजः, राजगम्भीरः, त्रैलोक्याधिपतिः, देवाधिदेवः, दैत्यराजः हिरण्यकशिपुः आगच्छति। सभासदः, विजयतां महाराज, विजयतां, विजयतां महाराज, विजयतां। हिरण्यकशिपुः, ह ह ह ह, अट्टहासेन सह, अहम् एव सर्वशक्तिमान् अस्मि, अहम् अमरः अस्मि। मन्त्री, सत्यं दैत्यराज, सुराः असुराः यक्षगन्धर्वकिन्नराः भवतः सर्वे भीताः तिष्ठन्ति। दैत्यपुरोहितः, भगवन्, देशे सर्वत्र भवतः एव पूजा भवति, अन्यदेवतानां पूजाराधनं न भवति। इतः परं यज्ञभागादिकम् अपि देवेभ्यः न केऽपि दास्यन्ति। हिरण्यकशिपुः, साधु साधु, अयि भो मन्त्रिन्, सर्वत्र जनाः मामेव ध्यायन्ति खलु? मन्त्री, देव, सर्वत्र भवतः एव नामकीर्तनं भवति, किन्तु। अधोमुखः मौनं तिष्ठति। हिरण्यकशिपुः सक्रोधम्, आह, जानामि जानामि, भवान् मम पुत्रस्य विषये वक्तुमिच्छति खलु? मन्त्री मन्दध्वनिना, सत्यं देव। हिरण्यकशिपुः, मम पुत्रकः एव मम शत्रुः अस्ति। कुलकलङ्कः स प्रह्लादः अहर्निशं मम शत्रोः हरेः गुणगानं करोति। सेनापतिः, स्वामिन्, गजस्य पददलेन अपि सः जीवति। हिरण्यकशिपुः, अहो, महदाश्चर्यम्। सेनापतिः, भवदाज्ञया वयम् उत्तुङ्गशिखरात् तं पातितवन्तः, तथापि स न मृतः। मन्त्री, रज्वा बद्ध्वा समुद्रमध्ये क्षिप्तवन्तः, तथापि। हिरण्यकशिपुः, हस्तौ मर्दयन् सक्रोधम्, आह, किं कर्वाणि एतस्य? रिपीट्, किं कर्वाणि एतस्य? किञ्चिद् विचिन्त्य
आस्तां तावत् उपायः मया चिन्तितः। द्रक्ष्यामि सः कथं जीविष्यति इति। वदन् सभातः निर्गतः। सर्वे निष्क्रान्ताः। हिरण्यकशिपुः: अयि भो अनुजे, होलिके होलिके, कुत्र असि त्वम्? इतः इतः। होलिका: प्रणमामि भ्रातः। कथं मां स्मरसि? किमर्थं दुःखितः भासि? किं कारणम् अस्य दुःखस्य? वद भ्रातः, वद। हिरण्यकशिपुः: अनुजे, त्वं जानासि एव, मम पुत्रः एव मम शत्रु जातः। क्षीणस्वरेण सर्वं वृत्तान्तं कथयति। पृष्ठसङ्ख्या 73। होलिका: भ्रातः, अलं चिन्तया। ब्रह्मणः वरप्रसादात् अग्निः मां न दहति। अहं ज्वालयिष्यामि प्रह्लादम्। आश्वस्तो भव। होलिका प्रह्लादकक्षं प्रविशति। प्रह्लादः होलिकां दृष्ट्वा पितृश्वसः आलिङ्गति। होलिका: अयि भो प्रह्लाद, आगच्छ, आवां क्रीडिष्यावः। प्रह्लादः सहर्षं: बाढम्। होलिका: प्रथमं त्वं माम् अन्विष्यसि। प्रह्लादः सहर्षं: साधु। होलिका प्रह्लादस्य नेत्रयोः पट्टिकां बध्नाति। किञ्चित् दूरे अग्निं प्रज्वालयति। स्वयम् अग्नौ उपविश्य कर्तलध्वनिना आह्वयति। होलिका: अत्र अहम्, अत्रस्मि, इतः। प्रह्लादः: अहो, तापम् अनुभवामि खलु अहम्। प्रह्लादः अग्निकुण्डस्य समीपं गच्छति। होलिका तम् अङ्के स्वीकरोति। होलिका: प्रह्लाद, अहं तव मृत्युः अस्मि। अहं त्वाम् अग्नये दास्यामि। अत्रेकं चित्रमस्ति। चित्रे होलिका प्रह्लादं कुक्षौ स्थाप्य अग्नेः मध्ये उपविशति। तस्याः परितः अग्निः प्रज्वाल्यमाना वर्तते। सा प्रह्लादस्य दाह्यमिच्छति। प्रह्लादश्च हस्तौ अञ्जलिं बद्ध्वा तूष्णीं तिष्ठति। तस्य नेत्रद्वये पट्टिका अस्ति। प्रह्लादः करौ बद्ध्वा हरिं स्मरति। ॐ नमो नारायणाय, ॐ नमो नारायणाय, ॐ नमो नारायणाय। नारायणस्य कृपया प्रह्लादः रक्षितः भवति। ब्रह्मणः वरस्य दुरुपयोगकारणात् अग्निः होलिकाम् एव ज्वालयति। होलिका अग्निदाहात् आर्दनादं कुर्वती प्राणान् त्यजति। पृष्ठसङ्ख्या 74। अत्र बृहदाकारम् एकं चित्रं प्रदत्तमस्ति। चित्रे क्रोधितः हिरण्यकश्यपः तिष्ठतः अस्ति। तस्य समक्षं प्रह्लादः अस्ति। तूष्णीं सः तिष्ठति। हिरण्यकशिपुः तं बालकं क्रोधेन तर्जयति, अङ्गुल्या च निर्दिशति। दैत्याः: अहो, किमेतत्? होलिका एव दग्धा। ततः प्रविशति प्रह्लादः, हिरण्यकशिपुः च। प्रह्लादः: ॐ नमो नारायणाय, ॐ नमो नारायणाय। हिरण्यकशिपुः सक्रोधं दन्तान् विघट्टयन्: आह, नारायण नारायण, दर्शय, कुत्रस्ति तव नारायणः? प्रह्लादः: तात श्रीहरिः तु सर्वत्र अस्ति। हिरण्यकशिपुः: किं ते हरिः अत्र अस्ति, तत्र अस्ति, सोपानेषु अस्ति, अथवा अस्मिन् स्तम्भे अस्ति? प्रह्लादः: नूनं हरिः सर्वत्र अस्ति, अस्मिन् स्तम्भे अपि अस्ति। हिरण्यकशिपुः: आह मूढ, पश्य पश्य, अनेन खड्गेन स्तम्भं भङ्क्ष्यामि। प्रह्लादः: ॐ नमो नारायणाय, ॐ नमो नारायणाय, ॐ नमो नारायणाय। हिरण्यकशिपुः स्तम्भं प्रहरति। महता गर्जनेन नृसिंहः स्तम्भात् बहिः आगच्छति। पृष्ठसङ्ख्या 75। नृसिंहः क्रोधेन सिंहगर्जनं कुर्वन्: रे पापात्मन्, अद्य तव मृत्युः सन्निहितः।
कालोऽहं तव। हिरण्यकशिपुः आदौ आश्चर्येण पश्यति, पुनः कथयति, आह असत्यवादिन्, अहं ब्रह्मदेवात् वरं प्राप्य अमरः अस्मि, त्वाम् एव मृत्युलोकं प्रेषयिष्यामि। तस्मिन् सन्ध्याकाले नृसिंहः हिरण्यकशिपुं केशेषु गृहीत्वा कर्षति। नृसिंहः, रे मूर्ख अधम, त्वं ब्रह्मदेवात् वरं प्राप्तवान् असि, तं वरम् अनुलङ्घ्य अहं त्वां मारयिष्यामि। अत्र पृष्ठे एकं चित्रं प्रदत्तमस्ति। चित्रे नृसिंहः स्तम्भं विदीर्य आत्मानं प्रकटयति। सः पराक्रमी अर्धः नरः अर्धः च सिंहः आसीत्। तस्य मुखं सिंहसदृशः, हस्तौ बृहद्नखाः सन्ति, पादौ च विशालनखैः स्तम्भं प्रहरति। तस्य पार्श्वे प्रह्लादः तूष्णीं स्थित्वा तं प्रणमति। सम्मुखं च हिरण्यकशिपुः हस्ते खड्गं धृत्वा विस्मयेन तं पश्यति। राजभवनस्य अन्तः बहिः च एतयोः मध्ये विद्यमानायां देहल्यां तं गृह्णाति। मूढ, पश्य, न त्वमसि भुवि न च स्वर्गे न वा पाताले न च आकाशे, न गृहाभ्यन्तरे बहिर्भागे वा, नायं दिवसो न वा रात्रिः, नाहं मनुष्यो न च पशुः, न अस्त्रेण न च शस्त्रेण निजनखैः तव वक्षःस्थलं विदीर्य हनिष्यामि। हिरण्यकशिपुः भीतः, प्रभो क्षमस्व मां क्षमस्व। नृसिंहः, अधम न ते अपराधः क्षम्यः। सिंहगर्जनं कुर्वन् हिरण्यकशिपुः वक्षः स्थलं भिनत्ति। अध्यापिका, एवं बालः प्रह्लादः ईश्वरः सर्वत्र अस्ति इति दर्शितवान्। अतएव उच्यते ईशावास्यम् इदं सर्वम् इति। पृष्ठसङ्ख्या 76। वयं शब्दार्थान् जानीमः। शब्दः, अर्थः, हिंदी, इंग्लिश, मातृभाषया अर्थं लिखन्तु। ईशावास्यम्, ईश्वरेण व्याप्तम्, ईश्वर से व्याप्त, प्रोवाइडेड बाय गॉड। राजगंभीरः, राजसु गंभीरः, राजाओं में कुशलतम, द बेस्ट अमंगेस्ट द किंग्स। कश्चन, कोऽपि जनः, कोई व्यक्ति, समवन, मेल। विजयताम, जयतु, विजयी होवे, लेट हिम बी विक्टोरियस। सर्वशक्तिमान, सर्वसामर्थ्यवान, सबसे अधिक शक्तिशाली, ऑल पावरफुल। यक्षाः, कुबेरस्य अनुचराः, यक्ष, यक्षास् टाइप ऑफ डेमिगॉड्स। गंधर्वाः, दिव्यगायकाः, गंधर्व, गंधर्वास् टाइप ऑफ डेमिगॉड्स। किन्नराः, किंपुरुषाः, देवानां जातिविशेषः, किन्नर, किन्नरास् टाइप ऑफ डेमिगॉड्स। यज्ञभागः, हविः, यज्ञ आहुति, यज्ञ ऑफरिंग। आराधनम, पूजनम, पूजा, वर्शिप। दास्यन्ति, दानं करिष्यन्ति, देंगे, शैल गिव। ध्यायन्ति, चिंतयन्ति, ध्यान करते हैं, मेडिटेट। नाम कीर्तनम, नाम स्तुतिः, नाम जपना, सिंगिंग द नेम इन प्रेज। सक्रोधम, कोपेन सह, क्रोध सहित, विद एंगर। खलु अव्ययम, ननु, निश्चित रूप से, इंडीड। कुल कलंकः, कुल पातकः, वंश को कलंकित करने वाला, वन हु ब्रिंग्स इल फेम टू द फैमिली। अहर्निशम, अहोरात्रः, दिन रात, डे एंड नाइट। पददलनेन, पद कुट्टनेन, पैरों के द्वारा कुचलने से, स्टैम्प्ड बाय फुट। उत्तुंग शिखरात, उन्नत पर्वतस्य अग्रभागात, ऊंचे पर्वत के शिखर से, फ्रॉम द पीक ऑफ हाई माउंटेन। रज्जवा, वराटकेन, रस्सी के द्वारा, बाय द रोप। पृष्ठ संख्या 77।
शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु। बद्ध्वा निबध्य बांधकर, हैविंग टाइड क्षिप्तवन्तः त्यक्तवन्तः फेंक दिया, दे थ्रू। विचिन्त्य चिंतनं कृत्वा सोचकर, हैविंग थॉट। द्रक्ष्यामि अवलोकयिष्यामि देखूंगा, शैल सी। निष्क्रांतः निर्गतः निकल गया, वेंट आउट। भासी प्रतीयसे लग रहे हो, सीम। वृत्तांतम वार्ताम वृत्तांत या घटना को, अकाउंट एनेक्डोट। अलम चिंतया चिंता मा कुरु चिंता मत करो, डू नॉट वरी। पितृश्वसः पितुः भगिनी, हे बुआ, हे पैटर्नल सिस्टर। बाढ़म निश्चयेन अवश्य, सर्टेनली। अन्वेष्यसि मार्गयिष्यसि ढूंढोगे, यू शैल सर्च। करतल ध्वनिना तालिका वादनेन ताली बजा करके, क्लैप साउंड। प्रज्वलयति उद्दीपयति जलाता है, काइंडलेस। इतः ततः रिपीट, इतः इतः। अनेन मार्गेण इस ओर, दिस वे। आर्तनादम चीत्कार क्रंदनम चिल्लाकर रोना, क्राई फॉर हेल्प। भंक्ष्यामि भग्नम करिष्यामि तोड़ दूंगा, शैल ब्रेक। सन्निहितः समागतः पास आया, केम नियर। कालोहम यमः अहम मैं मृत्यु हूँ, आई एम डेथ। मृत्युलोकम यमपुरम यमलोक, रिलेम ऑफ डेथ। कर्षति आकर्षति खींचता है, पुल्स। देहल्याम द्वारतले देहरी में, थ्रेशोल्ड। निज नखहि स्वस्य करजहि अपने नाखूनों से, बाय ओन नेल्स। अधम हे क्षुद्र जन, हे नीच। ओ लो कैलिबर पर्सन। क्षम्य सोढ़व्यः क्षमा करने योग्य, वर्दी ऑफ फॉरगिविंग। वक्षस्थलम उरहस्थलम छाती, चेस्ट। भिन्नति विदीर्णम करोति चीरता है, टीयर्स अपार्ट। पृष्ठ संख्या 8 अत्र इदम अवधेयं क वाक्ये उपकरणार्थे तृतीया विभक्तिः भवति, यथा हिरण्यकशिपुः खड्गेन स्तम्भं भञ्जयति। बालकः लेखन्या लिखति, पितामहः चषकेण क्षीरं पिबति। ख क्रियाविशेषण स्वभाववाचक शब्दानां तृतीया विभक्तिः भवति, यथा हिरण्यकशिपुः आश्चर्येण आह, नृसिंहः क्रोधेन गर्जति। तृतीया विभक्तेः रूपाणि। मूलशब्दः एकवचनं द्विवचनं बहुवचनं। बालक बालकेन बालकाभ्यां बालकैः। वृक्ष वृक्षेण वृक्षाभ्यां वृक्षैः। शिक्षक शिक्षकेण शिक्षकाभ्यां शिक्षकैः। तद् तेन ताभ्यां तैः। किं केन काभ्यां कैः इति पुल्लिङ्गशब्दाः। स्त्रीलिङ्गशब्दाः छात्रा छात्रया छात्राभ्यां छात्राभिः। शिक्षिका शिक्षिकया शिक्षिकाभ्यां शिक्षिकाभिः। गदा गदया गदाभ्यां गदाभिः। तद् तया ताभ्यां ताभिः। किं कया काभ्यां काभिः। नपुंसकलिङ्गशब्दाः वन वनेन वनाभ्यां वनैः। पुस्तक पुस्तकेन पुस्तकाभ्यां पुस्तकैः। फल फलेन फलाभ्यां फलैः। तद् तेन ताभ्यां तैः। किं केन काभ्यां कैः। पृष्ठ संख्या 9 उच्चैः पठन्तु अवगच्छन्तु च। लृट् लकारः भविष्यत्काले एतस्य लकारस्य प्रयोगः भवति। पठधातुः एकवचनं
द्विवचनं बहुवचनं। प्रथमपुरुषः पठिष्यति पठिष्यतः पठिष्यन्ति। मध्यमपुरुषः पठिष्यसि पठिष्यथः पठिष्यथ। उत्तमपुरुषः पठिष्यामि पठिष्यावः पठिष्यामः। वयं वाक्येषु लिट् लकारस्य प्रयोगं पठामः। एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः बालकः पाठं पठिष्यति। बालकौ पाठं पठिष्यतः। बालकाः पाठं पठिष्यन्ति। मध्यमपुरुषः त्वं पाठं पठिष्यसि। युवां पाठं पठिष्यथः। यूयं पाठं पठिष्यथ। उत्तमपुरुषः अहं पाठं पठिष्यामि। आवां पाठं पठिष्यावः। वयं पाठं पठिष्यामः। वयम् अभ्यासं कुर्मः। प्रश्नसङ्ख्या 1। अधः प्रदत्तानां प्रश्नानाम् एकपदेन उत्तराणि लिखन्तु। क. दैत्यराजः कः? अग्रे रिक्तस्थानं। ख. के हिरण्यकशिपुं ध्यायन्ति? अग्रे रिक्तस्थानं। ग. किं देवेभ्यः न दास्यन्ति? रिक्तस्थानं। घ. कस्य दलनेन अपि सः जीवति? रिक्तस्थानं। ङ. राक्षसाः कुतः प्रह्लादं पातितवन्तः? रिक्तस्थानं। च. हिरण्यकशिपुः कस्मात् वरं प्राप्तवान्? रिक्तस्थानं। छ. हरिः कुत्र अस्ति इति कः वदति? रिक्तस्थानं। रिक्तस्थानेषु आत्मना उत्तराणि लिखन्तु। पृष्ठसङ्ख्या 80। प्रश्नसङ्ख्या 2। अधः प्रदत्तानां प्रश्नानां पूर्णवाक्येन उत्तराणि लिखन्तु। अत्रेकं चित्रं प्रदत्तमस्ति। चित्रे हिरण्यकशिपुः बालकं क्रोधेन ताडयति, अङ्गुल्या निर्दिशति च। बालकः भीतः अस्ति। क. के भीताः तिष्ठन्ति? ख. प्रह्लादः अहर्निशं किं करोति? ग. प्रह्लादं कथं समुद्रे क्षिप्तवन्तः? घ. नृसिंहः कथं बहिः आगच्छति? ङ. हिरण्यकशिपुः केन स्तम्भं भक्षामि इति वदति? एतेषाम् उत्तराणि आत्मना लिखन्तु। प्रश्नसङ्ख्या 3। उदाहरणानुसारं रिक्तस्थानानि पूरयन्तु। अत्र प्रश्नानां समक्षम् एकं चित्रमस्ति। चित्रे एकः पण्डितः बालकं शिक्षयति। बालकः च गुरुं प्रणमति। क. एकम् उदाहरणं क भागे प्रदत्तमस्ति। रामेण रामाभ्यां रामहे। एवं प्रकारेण अग्रे रिक्तस्थानानि सन्ति। तेषु रिक्तस्थानेषु उदाहरणं दृष्ट्वा आत्मना रिक्तस्थानेषु उत्तराणि लिखन्तु। ख. चमसेन रिक्तस्थानं रिक्तस्थानं। ग. आचार्येण रिक्तस्थानं आचार्यै। घ. रिक्तस्थानं रिक्तस्थानं आसन्द्यै। ङ. बालिकया रिक्तस्थानं बालिकाभिः। च. रिक्तस्थानं पेटिकाभ्यां रिक्तस्थानं। छ. मित्रेण रिक्तस्थानं रिक्तस्थानं। ज. रिक्तस्थानं रिक्तस्थानं वस्त्रैः। प्रश्नसङ्ख्या 4। उदाहरणानुसारं रेखाङ्कितपदानि आधृत्य प्रश्ननिर्माणं कुर्वन्तु। अत्रेकम् उदाहरणं प्रदत्तमस्ति। यथा क. हिरण्यकशिपुः आगच्छति। हिरण्यकशिपुः एतत् रेखाङ्कितं पदमस्ति। तम् आधृत्य अग्रे प्रश्ननिर्माणम् अस्ति। कः आगच्छति? एवं प्रकारेण अन्येषु रिक्तस्थानेषु रेखाङ्कितपदानि आधृत्य प्रश्ननिर्माणं कृत्वा लिखन्तु। ख. सुरासुराः सर्वे भीताः भविष्यन्ति। सुरासुराः इति रेखाङ्कितं पदम्। अग्रे रिक्तस्थानं। ग. दैत्यराजः खड्गेन प्रहरति। अत्र खड्गेन इति रेखाङ्कितं पदम्। अग्रे रिक्तस्थानं। घ. अहं प्रह्लादं मारयिष्यामि। प्रह्लादम् इति रेखाङ्कितं पदम्। अग्रे रिक्तस्थानं। ङ. तात् हरिस्तु सर्वत्र अस्ति। सर्वत्र इति रेखाङ्कितं पदमस्ति। अग्रे रिक्तस्थानमस्ति। पृष्ठसङ्ख्या 81। च. पुत्रस्य विषये वक्तुम् इच्छति। पुत्रस्य इति रेखाङ्कितं पदमस्ति। अग्रे रिक्तस्थानं। छ.
नृसिंहः निजनखैः हिरण्यकशिपुं मारितवान्। निजनखैः इति रेखाङ्कितं पदमस्ति। अग्रे रिक्तस्थानम् अस्ति। रिक्तस्थानेषु आत्मना उत्तराणि लिखन्तु। प्रश्नसङ्ख्या 5। अधः प्रदत्तेषु रिक्तस्थानेषु तृतीयविभक्त्यन्तानि रूपाणि लिखन्तु। क अहं मम रिक्तस्थानं कोष्ठके खड्ग स्तम्भं भङ्क्ष्यामि। कोष्ठके प्रदत्त शब्दमादाय उचितविभक्तिं योजयित्वा रिक्तस्थाने लिखन्तु। ख प्रह्लादः गजस्य रिक्तस्थानं पददलन इति कोष्ठके अपि जीवति। ग सर्वे जनाः रिक्तस्थानं कोष्ठके नारायण इति पदम् अनुगृहीताः। घ रिक्तस्थानं कोष्ठके निज नख तव वक्षस्थलं विदीर्य मारयिष्यामि। ङ बालिकाः रिक्तस्थानं कोष्ठके शिक्षिका इति पदं सह चर्चां कुर्वन्ति। प्रश्नसङ्ख्या 6। उदाहरणानुसारं संयोज्य लिखन्तु। यथा एकम् उदाहरणं प्रदत्तमस्ति। क भागे रमा धन ईशः, अग्रे लिखितमस्ति रमेशः, अर्थात् रमा धन ईशः रमेशः इति निष्पन्नः। एवं प्रकारेण अन्येषु रिक्तस्थानेषु शब्दं योजयित्वा पूर्णपदं लिखन्तु। ख सुर धन ईश्वरः, अग्रे रिक्तस्थानं। ग नाग धन इन्द्रः, अग्रे रिक्तस्थानं। घ गज धन इन्द्रः, अग्रे रिक्तस्थानं। ङ माता धन इव, अग्रे रिक्तस्थानं। च राम धन इति, अग्रे रिक्तस्थानं। छ पर धन उपकारः, अग्रे रिक्तस्थानं। ज मम धन उपरि, अग्रे रिक्तस्थानं। झ सूर्य धन उदयः, अग्रे रिक्तस्थानं। य रामेण धन उक्तम्, अग्रे रिक्तस्थानं। ट तस्य धन उपरि, अग्रे रिक्तस्थानम्। अत्र एकं चित्रमस्ति। चित्रे ऐरावतः गजः वर्तते। तस्य उपरि इन्द्रः हस्ते खड्गं धृत्वा विराजते। पृष्ठसङ्ख्या 82। प्रश्नसङ्ख्या 7। उदाहरणानुसारं वाक्यानि वर्तमानकालतः भविष्यत्काले परिवर्तयन्तु। वर्तमानकालः भविष्यत्कालः। यथा एकम् उदाहरणं प्रदत्तमस्ति। क भागे सा आपणं गच्छति। उत्तरमस्ति सा आपणं गमिष्यति, अर्थात् वाक्ये वर्तमानकाले लिखितमस्ति, तस्य परिवर्तनं भविष्यत्काले करणीयमस्ति। एवं प्रकारेण अग्रे अपि वाक्यैः सह परिवर्तनं कृत्वा रिक्तस्थानेषु लिखन्तु। ख रमा क्रीडाङ्गणे क्रीडति, रिक्तस्थानं। ग बालाः फलानि खादन्ति, रिक्तस्थानं। घ ताः योगासनं कुर्वन्ति, रिक्तस्थानं। ङ अहं नित्यं पठामि, रिक्तस्थानं। च त्वं कस्मिन् विषये वदसि, रिक्तस्थानं। छ आवां पाठं लिखावः, रिक्तस्थानं। ज यूयं शालां गच्छतः, रिक्तस्थानं। झ ते बालिके वैद्ये भवतः, रिक्तस्थानं। य वयं श्लोकान् स्मरामः, रिक्तस्थानं। रिक्तस्थानेषु उत्तराणि लिखन्तु। प्रश्नसङ्ख्या 8। उदाहरणानुसारं रिक्तस्थानानि पूरयन्तु। एकवचनं, द्विवचनं, बहुवचनं। क यथा एकम् उदाहरणं प्रदत्तमस्ति। क भागे बालकः कार्यं करिष्यति, बालकौ कार्यं करिष्यतः, बालकाः कार्यं करिष्यन्ति। ख सः शालां गमिष्यति, रिक्तस्थानं। रिक्तस्थानं। ग त्वं श्लोकं वदिष्यसि, रिक्तस्थानं। रिक्तस्थानं। घ रिक्तस्थानं आवां पुस्तकानि दास्यावः, रिक्तस्थानं। ग रिपीट ङ रिक्तस्थानं। रिक्तस्थानं छात्राः प्रदर्शनीं द्रक्ष्यन्ति। च अहं भगवद्गीतां श्रोष्यामि, रिक्तस्थानं। रिक्तस्थानं। छ रिक्तस्थानं
बालिके कथां लेखिष्यतः। रिक्तस्थानं ज रिक्तस्थानं यूयं किं खादिष्यथः। अत्र रिक्तस्थानेषु उचितानि वाक्यानि लिखन्तु। पृष्ठसङ्ख्या 83 योग्यताविस्तरः। 1. एषा घटना नरसिंहपुराणे श्रीमद्भागवतपुराणे च वर्णिता अस्ति। एतयोः पुराणयोः रचयिता महर्षिः वेदव्यासः अस्ति। स एव 18 पुराणानि लिखितवान्। नरसिंहपुराणम् एकम् उपपुराणम् अस्ति। नृसिंहावतारविषये कांश्चन प्रमुखांशान् जानीमः। 1. बिहारराज्ये पूर्णियाजनपदे बनमनखी ग्रामे सिकलीगढधरहरा इति इतिहासप्रसिद्धं स्थानम्। 2. अस्मिन् एव स्थाने भगवान् नृसिंहः अवतारं प्राप्तवान् इति ख्यातिः वर्तते। 3. अत्रैव नृसिंहः हिरण्यकशिपोः वधं कृत्वा प्रह्लादस्य रक्षणं कृतवान्। 4. भक्तस्य प्रह्लादस्य हिरण्यकशिपोः च साम्राज्यम् अत्रैव आसीत्। 5. अधुनापि अत्र कश्चन विशालः बृहदाकारकः प्रसिद्धः माणिक्यनामकः स्तम्भः वर्तते। 6. यस्यां देहल्यां दैत्यराजस्य हिरण्यकशिपोः वधः जातः तस्याः एव देहल्याः पार्श्वस्थम्भः एषः इति जनश्रुतिः वर्तते। तस्य भञ्जनार्थं बहुधा प्रयासः कृतः तथापि न भग्नः इत्यपि श्रूयते। 7. हिरण्यकशिपोः अनुजायाः होलिकायाः दहनम् अत्रैव जातमिति मन्यते। 8. तदर्थमेव अत्रत्याः जनाः प्रतिवर्षं भस्मना मृत्तिकया च होलिकां क्रीडन्ति। 9. तदारभ्य भारतवर्षे जनाः होलिकोत्सवम् आचरन्ति इत्यपि ख्यातिः वर्तते। 10. अत्र नृसिंहस्य प्राचीनः देवालयः अपि अस्ति। सद्यः सः देवालयः पुनर्नवीकृतः। 11. अस्मिन् मन्दिरे ब्रह्मविष्णुमहेश्वरसहितं महेश्वरसहितं प्रायः 40 देवतानां प्रतिमाः सन्ति। 12. वैदिककाले होलिकोत्सवः वसन्तोत्सवरूपेणापि आचर्यते। 13. होलकः तृणाग्नौ भृष्टम् अर्धपक्वं धान्यं होरा इति हिन्दीभाषायां यदा नवगोधूमादि धान्यानि गृहेषु आगच्छन्ति तदा कृषकः प्रसन्नो भूत्वा अग्नौ हविः समर्प्य उत्सवम् आचरति। सः होलिकोत्सवः भवति। 14. शास्त्रेषु होलिकोत्सवः वासन्तीय नवसस्येष्टिः उच्यते। 2. भारतीयज्ञानपरम्परायां संस्कृतवाङ्मयस्य विशेषतः पुराणानां महती भूमिका वर्तते। प्रधानतया 18 पुराणानि सन्ति। मद्वयं भद्वयं चैव ब्रत्रयं वचतुष्टयम् अनापलिङ्गकूस्कानि पुराणानि प्रचक्षते। पृष्ठसङ्ख्या 84। मद्वयम् एकं मत्स्यपुराणं, द्वितीयं च मार्कण्डेयपुराणं। भद्वयम् इति भागवतपुराणं, भविष्यपुराणं। ब्रत्रयम् इति ब्रह्मपुराणं, ब्रह्माण्डपुराणं, ब्रह्मवैवर्तपुराणं। वचतुष्टयम् इति वायुपुराणं, वराहपुराणं, वामनपुराणं, विष्णुपुराणम्। अनापलिङ्गकूस्कानि अग्निपुराणम्, अ इति वर्णेन अग्निपुराणं, न नारदपुराणं, प पद्मपुराणं, लिङ्गपुराणं, कूस्कानि गरुडपुराणं, रिपीट् ग इति गरुडपुराणं, रिपीट् ग इति गरुडपुराणं, कु इति कूर्मपुराणं, स्कानि अर्थात् स्कन्दपुराणम् इति 18 पुराणानि सन्ति। परियोजनाकार्यम्
एकं मातापित्रोः शिक्षकस्य च साहाय्येन मानवानां षोडशसंस्काराणां नामानि लिखन्तु। 2. पुराणेभ्यः कामपि एकां कथां सङ्गृह्य लिखन्तु। कक्षायां श्रावयन्तु च। कार्यकलापः। कक्षायाः सर्वे छात्राः मिलित्वा अस्य नाटकस्य अभिनयं कुर्वन्तु। इति 7वां पाठः समाप्तः। 2 मिनट ब्रेक दे दीजिए मैम। सद्यः भवन्तः शृण्वन्तः 7वी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं। ध्वन्याङ्कनं वीरेन्द्र रावत। वाचनस्वरः डॉक्टर चंचल झा। निर्माण सहयोगिनः कुसुमलता। निर्देशनं निर्माणं च विमलेश चौधरी। प्रस्तुतिः च CIET NCERT नवदेहली भारतम्। सद्यः भवन्तः शृण्वन्तः 7वी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं। ध्वन्याङ्कनं वीरेन्द्र रावत। वाचनस्वरः डॉक्टर चंचल झा। निर्माण सहयोगिनः कुसुमलता। निर्देशनं निर्माणं च विमलेश चौधरी। प्रस्तुतिः च CIET NCERT नवदेहली भारतम्।